शिव प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि भवभीतिहरं सुरेशं, गंगाधरं वृषभवाहनमम्बिकेशं, खड्वाङ्गशूलवरदाभयहस्तमीशं, संसाररोगहरम् औषधम् अद्वितीयम्। प्रातर्नमामि गिरिशं गिरिजार्धदेहं, सर्गस्थितप्रलयकारणम् आदिदेवम्, विश्वेश्वरं विश्वविजितमनोभिरामं, संसाररोगहरम् औषधम् अद्वितीयम्। प्रातः भजामि शिवम् एकम् अनन्ताद्यं, वेदान्तवेद्यम् अनघं पुरुषं महान्तं, नामादिभेदरहितं षड्भावशून्यं, संसाररोगहरम् औषधम् अद्वितीयम्। प्रातः समुत्थाय शिवं विचिन्त्य श्लोकत्रयं ये अनुदिनं पठन्ति ते दुःखजातं बहुजन्म संसितं हित्वा पदं यान्ति तदेव शम्भो। ॐ